ॐ पार्वत्युवाच भगवन्स्त्वं परो देवः सर्वज्ञः सर्वपूजितः त्वल्लिङ्गमर्चितं देवैः ब्रह्मसूर्यादिकैरपि लभतेऽभिमतां सिद्धिं त्वामभ्यर्च्य वरप्रद त्वं जन्ममृत्युरहितः स्वयंभूः सर्वशक्तिमान् सदा ध्यायसि किं स्वामिन् दिग्वासा मदनान्तकः तपश्चरसि कस्मात् त्वं जटिलो भस्मधूसरः किं वा जपसि देवेश परं कौतूहलं हि मे अनुग्राह्या प्रिया तेऽस्मि तत्त्वं कथय सुव्रत महादेव उवाच नेदं कस्यापि कथितं गोपनीयमिदं मम किन्तु वक्ष्यामि ते भद्रे त्वं भक्ता सुप्रियासि मे पुरा सत्ययुगे देवि विशुद्धमतयोऽखिलाः जपन्ति विष्णुमेवैकं ज्ञात्वा सर्वेश्वरेश्वरं प्रयान्ति परमां वृद्धिम् ऐहिकामुष्मिकीं प्रिये यां न प्राप्ताः सुराः सर्वे ऋषयः क्लेशसंयुताः ते तां गतिं प्रपद्यन्ते ये नामकृतनिश्चयाः मन्मुखादपि संश्रुत्य देवा विष्णुबहिर्मुखाः वेदैः पुराणैः सिद्धान्तैः भिन्नैः विभ्रान्तचेतसः निश्चयं नाधिगच्छन्ति किं तत्त्वं किं परं पदं तुलापुरुषदानाद्यैः अश्वमेधादिभिर्मखैः वाराणसी प्रयागादितीर्थस्नानादिभिः प्रिये गयाश्राद्धादिभिः पित्र्यैः वेदपाठादिभिर्जपैः तपोभिरुग्रैः नियमैः यमैर्भूतदयादिभिः गुरुशुश्रूषणैः सत्यैः धर्मैर्वर्णाश्रमान्वितैः ज्ञानध्यानादिभिः सम्यक् चरितैः जन्मकोटिभिः न यान्ति तत्परं श्रेयो विष्णुं सर्वेश्वरेश्वरं सर्वभावैः समाश्रित्य पुराणपुरुषोत्तमम् अनन्यगतयो मर्त्या भोगिनोऽपि परन्तपे ज्ञानवैराग्यरहिता ब्रह्मचर्यादिवर्जिताः सर्वधर्मोज्झिता विष्णोः नाममात्रैकजल्पिनः सुखेन यां गतिं यान्ति न तां सर्वेऽपि धार्मिकाः स्मर्तव्यः सततं विष्णुः विस्मर्तव्यो न जातुचित् सर्वे विधिनिषेधाः स्युः एतस्यैव हि किङ्कराः किं तु ब्रह्मादयो देवा ऋषयश्च निरंहसः निर्भयं विष्णुनाम्ना वै यथेष्टं पदमागताः अलब्ध्वा च आत्मनः पूजां सम्यगाराधितो हरिः मयास्मादपि च श्रेष्ठा वाञ्छिताहं कृतात्मना ततः साक्षाज्जगन्नाथः प्रसन्नो भक्तवत्सलः अंशांशेन आत्मनैव एतान् पूजयामास केशवः देवान् पितॄन् द्विजान् हव्यकव्याद्यैः करुणामयः ततः प्रभृति पूज्यन्ते त्रैलोक्ये सचराचरे ब्रह्मादयः सुराः सर्वे प्रसादात् शार्ङ्गधन्वनः मां चोवाच यथा मत्तः पूज्यः श्रेष्ठो भविष्यसि त्वामाराध्य तथा शम्भो ग्रहीष्यामि वरं सदा द्वापरादौ युगे भूत्वा कलयामानुपादिषु स्वागमैः कल्पितैस्त्वं च जनान् मद्विमुखान् कुरु मां च गोपय येन स्यात् सृष्टिरेषोत्तरोत्तरा
ततस्तं प्रणिपत्याहमवोचं परमेश्वरं ब्रह्महत्या सहस्रस्य पापं शाम्येत् कथञ्चन न पुनस्तदविज्ञानं कल्पकोटिशतैरपि तस्मान्मया कृता स्पर्धा पवित्रः स्यां कथं हरे तन्मे कथय गोविन्द प्रायश्चित्तं यदीच्छसि ततः प्रसन्नो भगवान् अवोचत्तत्त्वमात्मनः येनाहमधिकस्तस्मात् अभवं नगनन्दिनि तमेव तपसा नित्यं भजामि स्तौमि चिन्तये तेनाद्वितीयमहिमा जगत्पूज्योऽस्मि पार्वती पार्वत्युवाच तन्मे कथय देवेश यथाहमपि शङ्कर सर्वेश्वरी निरुपमा तव स्यां सदृशी प्रभो महादेव उवाच साधु साधु त्वया पृष्टं विष्णोर्भगवतः प्रिये नाम्नां सहस्रं वक्ष्यामि मुख्यं त्रैलोक्यमुक्तिदम् ॐ अस्य श्रीविष्णोर्नामसहस्रस्तोत्रस्य श्रीमहादेवऋषिः अनुष्टुप्छन्दः परमात्मा देवता ह्रीं बीजं श्रीं शक्तिः क्लीं कीलकं चतुर्वर्गधर्मार्थकाममोक्षार्थे जपे विनियोगः ॐ वासुदेवाय विद्महे महाहंसाय धीमहि तन्नो विष्णुः प्रचोदयात् अङ्गन्यासकरन्यासविधिपूर्वं यदा पठेत् तत्फलं कोटिगुणितं भवत्येव न संशयः श्रीवासुदेवः परं ब्रह्मेति हृदयं मूलप्रकृतिरिति शिरः महावराह इति शिखा सूर्यवंशध्वज इति कवचं ब्रह्मादिकाम्यलालित्य जगदाश्चर्यशैशवम् इति नेत्रं पार्थार्थखण्डिताशेष इत्यस्त्रं नमो नारायणायेति न्यासं सर्वत्र कारयेत् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धशुद्धसत्त्वाय महाहंसाय धीमहि तन्नो देवः प्रचोदयात् क्लीं कृष्णाय विद्महे ह्रीं रामाय धीमहि तन्नो देवः प्रचोदयात् शं नृसिंहाय विद्महे श्रीकण्ठाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ वासुदेवाय विद्महे देवकीसुताय धीमहि तन्नः कृष्णः प्रचोदयात् ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय नमः स्वाहा इति मन्त्रं समुच्चार्य यजेद्वा विष्णुमव्ययं श्रीनिवासं जगन्नाथं ततः स्तोत्रं पठेत् सुधीः ॐ वासुदेवः परं ब्रह्म परमात्मा परात्परः परं धाम परं ज्योतिः परं तत्त्वं परं पदं परः शिवः परो ध्येयः परं ज्ञानं परागतिः परमार्थः परश्रेष्ठः परानन्दः परोदयः परोव्यक्तात् परं व्योम परमर्दिः परेश्वरः निरामयो निर्विकारो निर्विकल्पो निराश्रयः निरञ्जनो निरालम्बो निर्लेपो निरवग्रहः निर्गुणो निष्कलोऽनन्तो अभयो चिन्त्योऽचलोञ्चितः अतीन्द्रियो अमितोपारो नित्यो अनीहोऽव्ययोक्षयः
सर्वज्ञः सर्वगः सर्वः सर्वदः सर्वभावनः सर्वशास्ता सर्वसाक्षी पूज्यः सर्वस्य सर्वदृक् सर्वशक्तिः सर्वसारः सर्वात्मा सर्वतोमुखः सर्ववासः सर्वरूपः सर्वादिः सर्वदुःखः सर्वार्थः सर्वतो भद्रः सर्वकारणकारणं सर्वातिशयितः सर्वाध्यक्षः सर्वेश्वरेश्वरः षड्विंशको महाविष्णुः महागुह्यो महाविभुः नित्योदितो नित्ययुक्तो नित्यानन्दः सनातनः मायापतिर्योगपतिः कैवल्यपतिरात्मभूः जन्ममृत्युजरातीतः कालातीतो भवातिगः पूर्णः सत्यः शुद्धबुद्धस्वरूपो नित्यचिन्मयः योगप्रियो योगगम्यो भवबन्धैकमोचकः पुराणपुरुषः प्रत्यक् चैतन्यः पुरुषोत्तमः वेदान्तवेद्यो दुर्ज्ञेयस्तापत्रयविवर्जितः ब्रह्मविद्याश्रयो नगः स्वप्रकाशः स्वयं प्रभुः सर्वोपाय उदासीनः प्रणवार्थः सर्वतः समः सर्वानवद्यो दुष्प्राप्यस्तुरीयस्तमसः परः कूटस्थः सर्वसंश्लिष्टो वाङ्मनोगोचरातिकः संकर्षणः सर्वहरः कालः सर्वभयङ्करः अनुल्लङ्घ्यश्चित्रगतिः महारुद्रो दुरासदः मूलप्रकृतिरानन्दः प्रद्युम्नो विश्वमोहनः महामायो विश्वबीजं परशक्तिः सुखैकभूः सर्वकाम्यो अनन्तलीलः सर्वभूतवशङ्करः अनिरुद्धः सर्वजीवो हृषीकेशो मनःपतिः निरुपाधिप्रियो हंसो अक्षरः सर्वनियोजकः ब्रह्मप्राणेश्वरः सर्वभूतभृद्देहनायकः क्षेत्रज्ञः प्रकृतिस्वामी पुरुषो विश्वसूत्रधृक् अन्तर्यामी त्रिधामा अन्तःसाक्षी निर्गुण ईश्वरः योगिगम्यः पद्मनाभः शेषशायी श्रियः पतिः श्रीशिवोपास्य पादाब्जो नित्यश्रीः श्रीनिकेतनः नित्यवक्षस्थलस्तश्रीः श्रीनिधिः श्रीधरो हरिः वश्यश्रीर्निश्चलश्रीदो विष्णुः क्षीराब्धिमन्दिरः कौस्तुभोद्भासितोरस्को माधवो जगदार्तिः श्रीवत्सवक्षा निस्सीमकल्याणगुणभाजनं पीताम्बरो जगन्नाथो जगत्त्राता जगत्पिता जगद्बन्धुः जगत्स्रष्टा जगद्दाता जगन्निधिः जगदेकस्फुरद्वीर्यो नाहं वादी जगन्मयः सर्वाश्चर्यमयः सर्वसिद्धार्थः सर्वरञ्जितः सर्वामोघोद्यमो ब्रह्मरुद्राद्युत्कृष्टचेतनः शम्भोः पितामहो ब्रह्मपिता शक्राध्यधीश्वरः सर्वदेवप्रियः सर्वदेवमूर्तिरनुत्तमः सर्वदेवैकशरणं सर्वदेवैकदेवता यज्ञभुग्यज्ञफलदो यज्ञेशो यज्ञभावनः यज्ञत्राता यज्ञपुमान् वनमाली द्विजप्रियः द्विजैकमानदो विप्रकुलदेवोऽसुरान्तकः सर्वदुष्टान्तकृत् सर्वसज्जनानन्यपालकः सप्तलोकैकजठरः सप्तलोकैकमण्डनः सृष्टिस्थित्यन्तकृच्चक्री शार्ङ्गधन्वा गदाधरः शङ्खबृन्नन्दकी पद्मपाणिर्गरुडवाहनः अनिर्देश्यवपुः सर्वपूज्यः त्रैलोक्यपावनः अनन्तकीर्तिः निस्सीमपौरुषः सर्वमङ्गलः सूर्यकोटिप्रतीकाशो यमकोटिदुरासदः कन्दर्पकोटिलावण्यो दुर्गाकोट्यरिमर्दनः समुद्रकोटिगम्भीरः तीर्थकोटिसमाह्वयः
ब्रह्मकोटिजगत्स्रष्टा वायुकोटिमहाबलः कोटीन्दुजगदानन्दी शम्भुकोटिमहेश्वरः कुबेरकोटिलक्ष्मीवान् शक्रकोटिविलासवान् हिमवत्कोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो यज्ञकोटिसमार्चनः सुधाकोटिस्वास्थ्यहेतुः कामदुःकोटिकामदः ब्रह्मविद्याकोटिरूपः शिपिविष्टः शुचिश्रवाः विश्वम्भरस्तीर्थपादः पुण्यश्रवणकीर्तनः आदिदेवो जगज्जैत्रो मुकुन्दः कालनेमिः वैकुण्ठोऽनन्तमाहात्म्यो महायोगेश्वरोत्सवः नित्यतृप्तोलसद्भावो निःशङ्को नरकान्तकः दीनानाथैकशरणं विश्वैकव्यसनापहः जगत्कृपाक्षमो नित्यं कृपालुः सज्जनाश्रयः योगेश्वरः सदोदीर्णो वृद्धिक्षयविवर्जितः अधोक्षजो विश्वरेताः प्रजापतिशताधिपः शक्रब्रह्मार्चितपदः शम्भुब्रह्मोर्ध्वदामगः सूर्यसोमेक्षणो विश्वभोक्ता सर्वस्य पारगः जगत्सेतुः धर्मसेतुधरो विश्वधुरन्धरः निर्ममोऽखिललोकेशो निस्सङ्गोऽद्भुतभोगवान् वश्यमायो वश्यविश्वो विश्वक्सेनः सुरोत्तमः सर्वश्रेयः पतिर्दिव्यो अनर्घ्यभूषणभूषितः सर्वलक्षणलक्षण्यः सर्वदैत्येन्द्रदर्पः समस्तदेवसर्वस्वं सर्वदैवतनायकः समस्तदेवकवचं सर्वदेवशिरोमणिः समस्तदेवतादुर्गः प्रपन्नाशनिपञ्जरः समस्तभयहृन्नामा भगवान् विष्टरश्रवाः विभुः सर्वहितोदर्को हतारिः स्वर्गतिप्रदः सर्वदैवतजीवेशो ब्राह्मणादिनियोजकः ब्रह्मशम्भुपरार्धायुः ब्रह्मज्येष्ठः शिशुस्वराट् विराट्भक्तपराधीनः स्तुत्यः स्तोत्रार्थसाधकः परार्थकर्ता कृत्यज्ञः स्वार्थकृत्यसदोज्झितः सदानन्दः सदा भद्रः सदा शान्तः सदा शिवः सदा प्रियः सदा तुष्टः सदा पुष्टः सदार्चितः सदा पूतः पावनाग्न्यो वेदगुह्यो वृषाकपिः सहस्रनामात्रियुगः चतुर्मूर्तिश्चतुर्भुजः भूतभव्यभवन्नाथो महापुरुषपूर्वजः नारायणो मञ्जुकेशः सर्वयोगविनिःसृतः वेदसारो यज्ञसारः सामसारस्तपोनिधिः साध्यश्रेष्ठः पुराणर्षिः निष्ठा शान्तिः परायणं शिवस्त्रिशूलविध्वंसी श्रीकण्ठैकवरप्रदः नरः कृष्णो हरिः धर्मनन्दनो धर्मजीवनः आदिकर्ता सर्वसत्यः सर्वस्त्रीरत्नदर्पः त्रिकालजितकन्दर्प उर्वशी शृङ्मुनीश्वरः आद्यः कविर्हयग्रीवः सर्ववागीश्वरेश्वरः सर्वदेवमयो ब्रह्मगुरुः वागीश्वरीपतिः अनन्तविद्याप्रभवो मूलाविद्याविनाशकः सार्वज्ञतो न मज्जाड्यनाशको मधुसूदनः अनेकमन्त्रकोटीशः शब्दब्रह्मैकपारगः आदिविद्वान् वेदकर्ता वेदात्मा श्रुतिसागरः ब्रह्मार्थवेदाहरणः सर्वविज्ञानजन्मभूः विद्याराजो ज्ञानमूर्तिः ज्ञानसिन्धुरखण्डधीः मत्स्यदेवो महाशृङ्गो जगद्बीजवहित्रदृक्
लीलाव्याप्ताखिलाम्भोधिः ऋग्वेदादिप्रवर्तकः आदिकूर्मोऽखिलाधारस्तृणीकृतजगद्भरः अमरीकृतदेवौघः पीयूषोत्पत्तिकारणम् आत्माधारो धराधारो यज्ञाङ्गो धरणीधरः हिरण्याक्षहरः पृथ्वीपतिः श्राद्धादिकल्पकः समस्तपितृभीतिघ्नः समस्तपितृजीवनम् हव्यकव्यैकफलदायकः रोमान्तर्लीनजलधिः क्षोभिताशेषसागरः महावराहो यज्ञघ्नध्वंसको याज्ञिकाश्रयः श्रीनृसिंहो दिव्यसिंहः सर्वानिष्टार्थदुःखः एकवीरोद्भुतबलो यन्त्रमन्त्रैकभञ्जनः ब्रह्मादिदुस्सहज्योतिः युगान्ताग्न्यतिभीषणः कोटिवज्राधिकनको जगद्दुष्प्रेक्ष्यमूर्तिधृक् मातृचक्रप्रमथनो महामातृगणेश्वरः अचिन्त्यामोघवीर्याढ्यः समस्तासुरघस्मरः हिरण्यकशिपुच्छेदी कालः सङ्कर्षणीपतिः कृतान्तवाहनः सद्यः समस्तभयनाशनः सर्वविघ्नान्तकः सर्वसिद्धिदः सर्वपूरकः समस्तपातकध्वंसी सिद्धिमन्त्रादिकाह्वयः भैरवेशो हरार्तिघ्नः कालकोटिदुरासदः दैत्यगर्भस्राविनामा स्फुटब्रह्माण्डगर्जितः स्मृतमात्राखिलत्राता अद्भूतरूपो महाहरिः ब्रह्मचर्यशिरः पिण्डी दिक्पालो अर्धाङ्गभूषणः द्वादशार्कशिरोदामा रुद्रशीर्षैकनूपुरः योगिनीग्रस्तगिरिजात्राता भैरवतर्जकः वीरचक्रेश्वरो अत्युग्रो यमारिः कालसंवरः क्रोधेश्वरो रुद्रचण्डी परिवारादिदुष्टभृक् सर्वाक्षोभ्यो मृत्युः कालमृत्युनिवर्तकः असाध्यसर्वरोगघ्नः सर्वदुर्ग्रह सौम्यकृत् गणेशकोटिदर्पघ्नो दुस्सहाशेषगोत्रः देवदानवदुर्दर्शो जगद्भयदभीषकः समस्तदुर्गतित्राता जगद्भक्षकभक्षकः उग्रेशोऽम्बरमार्जारः कालमूषकभक्षकः अनन्तायुधदोर्दण्डी नृसिंहो वीरभद्रजित् योगिनी चक्रगुह्येशः शक्रारिपशुमांसभुक् रुद्रो नारायणो मेषरूपशङ्करवाहनः मेषरूपशिवत्राता दुष्टशक्तिसहस्रभुक् तुलसीवल्लभो वीरो वामाचाराखिलेष्टदः महाशिवः शिवारूढो भैरवैककपालधृक् झिल्लिचक्रेश्वरः शक्रदिव्यमोहनरूपदः गौरीसौभाग्यदो मायानिधिर्मायाभयापहः ब्रह्मतेजोमयो ब्रह्मश्रीमयश्च त्रयीमयः सुब्रह्मण्यो बलिध्वंसी वामनोदिति दुःखः उपेन्द्रो नृपतिर्विष्णुः कश्यपान्वयमण्डनः बलिस्वाराज्यतः सर्वदेवविप्रान्नदोच्युतः उरुक्रमस्तीर्थपादः त्रिपदस्तस्त्रविक्रमः व्योमपादः स्वपादाम्बः पवित्रितजगत्त्रयः ब्रह्मेशाद्यभिवन्द्याङ्घ्रिः द्रुतधर्मा हि धावनः अचिन्त्याद्भुतविस्तारो विश्ववृक्षो महाबलः राहुमूर्धापराङ्गच्छित् भृगुपत्नी शिरोहरः पापात्रस्तः सदा पुण्यो दैत्याशानित्यखण्डकः पूरिताखिलदेवाशो विश्वार्थैकावतारकृत्
स्वमाया नित्यगुप्तात्मा भक्तचिन्तामणिः सदा वरदः कार्तवीर्यादिराजराज्यप्रदो नगः विश्वश्लाघ्योमिताचारो दत्तात्रेयो मुनीश्वरः पराशक्तिसदाश्लिष्टो योगानन्दसदोन्मदः समस्तेन्द्रारितेजोहृत् परमामृतपद्मपः अनसूयागर्भरत्नं भोगमोक्षसुखप्रदः जमदग्निकुलादित्यो रेणुकाद्भुतशक्तिदृक् मातृहत्यादिनिर्लेपः स्कन्दजिद्विप्रराज्यदः सर्वक्षत्रान्तकृद्वीर दर्पः कार्तवीर्यजित् सप्तद्वीपवती दाता शिवार्चकयशः प्रदः भीमः परशुरामश्च शिवाचार्यैकविश्वभूः शिवाखिलज्ञानकोशो भीष्माचार्योऽग्निदैवतः द्रोणाचार्यगुरुर्विश्वजैत्रधन्वा कृतान्तजित् अद्वितीयतपोमूर्तिः ब्रह्मचर्यैकदक्षिणः मनुश्रेष्ठः सतां सेतुः महीयान् वृषभो विराट् आदिराजः क्षितिपिता सर्वरत्नैकदोहकृत् पृथुर्जन्माद्यैकदक्षो गीः श्रीकीर्तिस्वयंवृतः जगद्वृत्तिप्रदश्चक्रवर्तिश्रेष्ठो द्वयास्त्रदिक् सनकादिमुनिप्राप्य भगवद्भक्तिवर्धनः वर्णाश्रमादिधर्माणां कर्ता वक्ता प्रवर्तकः सूर्यवंशध्वजो रामो राघवः सद्गुणार्णवः काकुत्स्थो वीरराजार्यो राजधर्मधुरन्धरः नित्यस्वस्थाश्रयः सर्वभद्रग्राही शुभैकदृक् नररत्नं रत्नगर्भो धर्माध्यक्षो महानिधिः सर्वश्रेष्ठाश्रयः सर्वशस्त्रास्त्रग्रामवीर्यवान् जगदीशो दाशरथिः सर्वरत्नाश्रयो नृपः समस्तधर्मसूः सर्वधर्मद्रष्टाखिलार्तिः अतीन्द्रो ज्ञानविज्ञान पारद्रष्टा क्षमाम्बुधिः सर्वप्रकृष्टः शिष्टेष्टो हर्षशोकाद्यनाकुलः पित्राज्ञात्यक्तसाम्राज्यः सपत्नोदयनिर्भयः गुहादेशार्पितैश्वर्यः शिवस्पर्धा जटाधरः चित्रकूटाप्तरत्नाद्रिः जगदीशो वनेचरः यथेष्टामोघसर्वास्त्रो देवेन्द्रतनयाक्षिः ब्रह्मेन्द्रातिनतैषिको मारीचघ्नो विराधः ब्रह्मशापहताशेष दण्डकारण्यपावनः चतुर्दशसहस्रोग्र रक्षोघ्नैकशरैकधृक् खरारिस्त्रिशिरोहन्ता दूषणघ्नो जनार्दनः जटायुषोऽग्निगतिदो अगस्त्यसर्वस्वपात्रराट् लीलाधनुष्कोट्यपास्तदुन्दुभ्यस्ति महाचलः सप्ततालव्यधाकृष्टध्वस्तपातालदानवः सुग्रीवराज्यदोहीनमनसैवाभयप्रदः हनुमद्रुद्रमुख्येशः समस्तकपिदेहभृत् सनागदैत्यबाणैकव्याकुलीकृतसागरः संलेच्यकोटिबाणैकशुष्कनिर्दग्धसागरः समुद्राद्भुतपूर्वैकबद्धसेतुर्यशोनिधिः असाध्यसाधको लङ्कासमूलोत्साददक्षिणः वरदृप्तजगच्छल्यपौलस्त्यकुलकृन्तनः रावणिघ्नः प्रहस्तच्चित्कुम्भकर्णभिदुर्ग्रः रावणैकशिरश्चेत्था निःशङ्केन्द्रैकराज्यदः स्वर्गास्वर्गत्विविच्छेदी देवेन्द्रारातिनिर्हरः
रक्षो देवत्वहृद्धर्मा धर्मत्वग्रः पुरुष्टुतः नतिमात्रदशास्यारिः दत्तराज्यविभीषणः सुधावृष्टिमृताशेष स्वसैन्योज्जीवनैककृत् देवब्राह्मणनामैकधाता सर्वामरार्चितः ब्रह्मसूर्येन्द्ररुद्रादि वन्द्यायितशताप्रियः अयोध्याखिलराजाग्र्यः सर्वभूतमनोहरः स्वाम्यतुल्यकृपादण्डो हीनोत्कृष्टैकसत्प्रियः स्वपक्ष्यादिन्यायदर्शी हीनार्थादिकसाधकः वधव्याजानुचितकृत्तारकोऽखिलतुल्यकृत् पार्वत्यधिक्यमुक्तात्मा प्रियात्यक्तस्मरारिजित् साक्षात् कुशलवत् छद्मद्रावितो ह्यपराजितः कोशलेन्द्रो वीरबाहुः सत्यार्थत्यक्तसोदरः शरसन्धाननिर्धूत धरणीमण्डलो जयः ब्रह्मादिकामसान्निध्य सनाथीकृतदैवतः ब्रह्मलोकाप्तचाण्डालादि अशेषप्राणिसार्थकः स्वर्णीतगर्दभश्वादिः चिरायोध्यावनैककृत् रामो द्वितीयसौमित्रिः लक्ष्मणः प्रहतेन्द्रजित् विष्णुभक्तः स रामाङ्घ्रि पादुकाराज्यनिर्वृतिः भरतो सह्यगन्धर्व कोटिघ्नो लवणान्तकः शत्रुघ्नो वैद्यराट् आयुर्वेदगर्भौषधीपतिः नित्यामृतकरो धन्वन्तरिः यज्ञो जगद्दरः सूर्यारिघ्नः सुराजीवो दक्षिणेशो द्विजप्रियः छिन्नमूर्धापदेशार्कः शेषाङ्गस्तापितामरः विश्वार्था शेषकद्रास्त्र शिरश्छेदाक्षताकृतिः वाजपेयादिनामाग्निः वेदधर्मपरायणः श्वेतद्वीपपतिः साङ्ख्यप्रणेता सर्वसिद्धिराट् विश्वप्रकाशितज्ञानयोगमोहतमिस्रः देवहूत्यात्मजः सिद्धः कपिलः कर्दमात्मजः योगस्वामी ध्यानभङ्ग सगरात्मजभस्मकृत् धर्मो वृषेन्द्रः सुरभीपतिः शुद्धात्मभावितः शम्भुस्त्रिपुरदाहैकस्थैर्यविश्वरथोद्वहः भक्तशम्भुजितो दैत्यामृतवापी समस्तपः महाप्रलयविश्वैकद्वितीयोऽखिलनागराट् शेषदेवः सहस्राक्षः सहस्रास्य शिरोभुजः फणामणिकणाकार योजिताच्छाम्बुदक्षितिः कालाग्निरुद्रजनको मुशलास्त्रो हलायुधः नीलाम्बरो वारुणीशो मनोवाक्कायदोषः असन्तोषदृष्टिमात्र पातितैकदशाननः बिलसंयमनो घोरो रौहिणेयः प्रलम्बः मुष्टिकघ्नो द्विविधः कालिन्दीकर्षणो बलः रेवतीरमणः पूर्वभक्तिखेदाच्युताग्रजः देवकी वसुदेवाह्व कश्यपादिति नन्दनः वार्ष्णेयः सात्वतां श्रेष्ठः शौरिर्यदुकुलेश्वरः नराकृतिः परं ब्रह्म सव्यसाचिवरप्रदः ब्रह्मादिकाम्य लालित्य जगदाश्चर्यशैशवः पूतनाग्नः शकटभित् यमलार्जुनभञ्जकः वातासुरारिः केशिघ्नो धेनुकारिर्गवीश्वरः दामोदरो गोपदेवो यशोदानन्ददायकः कालीयमर्दनः सर्वगोपगोपीजनप्रियः लीलागोवर्धनधरो गोविन्दो गोकुलोत्सवः
अरिष्टमतनः कामोन्मत्तगोपीविमुक्तिदः सद्यः कुवलया पीडघाती चाणूरमर्दनः कंसारिरुग्रसेनादि राज्यव्यापारितामरः सुधर्माङ्कित भूर्लोको जरासन्धबलान्तकः त्यक्तभग्नजरासन्धो भीमसेनयशःप्रदः सान्दीपनिमृतापत्यदाता कालान्तकादिजित् समस्तनारकत्राता सर्वभूपतिकोटिजित् रुक्मिणीरमणो रुक्मिशासनो नरकान्तकः समस्तसुन्दरीकान्तो मुरारिर्गरुडध्वजः एकाकिजितरुद्रार्क मरुदाध्यखिलेश्वरः देवेन्द्रदर्पः कल्पद्रुमालङ्कृतभूतलः बाणबाहुसहस्रच्चित् नन्द्यादिगणकोटिजित् लीलाजितमहादेवो महादेवैकपूजितः इन्द्रार्थार्जुननिर्भङ्गजयदः पाण्डवैकधृक् काशीराजशिरश्चेत्ता रुद्रशक्त्यैकमर्दनः विश्वेश्वरप्रसादाढ्यः काशीराजसुतार्दनः शम्भुप्रतिज्ञा विध्वंसी काशीनिर्दग्धनायकः काशीशगणकोटिघ्नो लोकशिक्षाद्विजार्चकः शिवतीव्रतपोवश्यः पुरा शिववरप्रदः शङ्करैकप्रतिष्ठादृक् स्वांशशङ्करपूजकः शिवकन्याव्रतपतिः कृष्णारूपशिवारिः महालक्ष्मीवपुर्गौरी त्राता वैदलवृत्रः स्वधाममुचुकुन्दैक निष्कालयवनेष्टकृत् यमुनापतिरानीत परिलीनद्विजात्मजः श्रीदामरङ्गभक्तार्त भूम्या नीतैन्द्रवैभवः दुर्वृत्तशिशुपालैक मुक्तिदो द्वारकेश्वरः आचाण्डालादिकप्राप्य द्वारकानिधिकोटिकृत् अक्रूरोद्धवमुख्यैक भक्तः स्वच्छन्दमुक्तिदः सबालस्त्रीजलक्रीडा अमृतवापी कृतार्णवः ब्रह्मास्त्रदग्धगर्भस्थ परीक्षित जीवनैककृत् परिलीनद्विजसुतानेतार्जुनमदापहः गूढमुद्राकृतिग्रस्त भीष्माद्यखिलकौरवः यथार्थखण्डिताशेष दिव्यास्त्रपार्थमोहहृत् गर्भशापच्छलध्वस्त यादवोर्वीभरापहः जराव्याधारिगतिदः स्मृतमात्राखिलेष्टदः कामदेवो रतिपतिः मन्मथः शम्बरान्तकः अनङ्गोजितगौरीशो रतिकान्तः सदेप्सितः पुष्पेषु विश्वविजयी स्मरः कामेश्वरीप्रियः उषापतिः विश्वकेतुः विश्वतृप्तोऽधिपूरुषः चतुरात्मा चतुर्व्यूहश्चतुर्युगविधायकः चतुर्वेदैकविश्वात्मा सर्वोत्कृष्टांशकोटिसूः आश्रमात्मा पुराणर्षिर्व्यासः शाखासहस्रकृत् महाभारतनिर्माता कवीन्द्रो वादरायणः कृष्णद्वैपायनः सर्वपुरुषार्थैकबोधकः वेदान्तकर्ता ब्रह्मैकव्यञ्जकः पुरुवंशकृत् बुद्धो ध्यानजिताशेष देवदेवी जगत्प्रियः निरायुधो जगज्जैत्रः श्रीधनो दुष्टमोहनः दैत्यवेदबहिष्कर्ता वेदार्थश्रुतिगोपकः शौद्धोदनिर्दृष्टदिष्टः सुखदः सदसस्पतिः यथा योग्याखिलकृपः सर्वशून्यो अखिलेष्टदः
चतुष्कोटिपृथक्तत्त्वप्रज्ञापारमितेश्वरः पाखण्डवेदमार्गेशः पाखण्डश्रुतिगोपकः कल्की विष्णुयशः पुत्रः कलिकालविलोपकः समस्तम्लेच्छदुष्टघ्नः सर्वशिष्टद्विजातिकृत् सत्यप्रवर्तको देवद्विजदीर्घक्षुधापहः अश्ववारादिरेवन्तः पृथ्वी दुर्गतिनाशनः सद्यः क्ष्मानन्तलक्ष्मीकृन्नष्टनिःशेषधर्मवित् अनन्तस्वर्णयागैक हेमपूर्णाखिलद्विजः असाध्यैकजगच्छास्ता विश्वबन्धो जयध्वजः आत्मतत्त्वादिपः कर्तृश्रेष्ठो विधिरुमापतिः भर्तृश्रेष्ठः प्रजेशाग्र्यो मरीचिर्जनकाग्रणीः कश्यपो देवराडीन्द्रः प्रह्लादो दैत्यराक्षसी नक्षत्रेशो रविस्तेजः श्रेष्ठः शुक्रः कवीश्वरः महर्षिराड्भृगुः विष्णुरादित्येशो बलिस्वराट् वायुर्वह्निः शुचिश्रेष्ठः शङ्करो रुद्रराड्गुरुः विद्वत्तमश्चित्ररथो गन्धर्वाग्र्यो अक्षरोत्तमः वर्णादिरग्र्यस्त्री गौरी शक्त्यग्र्या श्रीश्च नारदः देवर्षिराट् पाण्डवाग्र्यो अर्जुनो वादः प्रवादराट् पावनः पावनेशानो वरुणो यादसाम्पतिः गङ्गातीर्थोत्तमोद्यूतं छलकाग्र्यं वरौषधम् अन्नं सुदर्शनोऽस्त्राग्र्यं वज्रं प्रहरणोत्तमम् उच्चैश्रवा वाजिराज ऐरावतैभेश्वरः अरुन्धती एकपत्नीशो ह्यश्वत्थो अशेषवृक्षराट् अध्यात्मविद्या विद्याग्र्यः प्रणवश्छन्दसांवरः मेरुः गिरिपतिर्मार्गो मासाग्र्यः कालसत्तमः दिनाद्यात्मा पूर्वसिद्धः कपिलः सामवेदराट् तार्क्ष्यः खगेन्द्रऋत्वग्र्यो वसन्तः कल्पपादपः दातृश्रेष्ठः कामधेनुः आर्तिघ्नाग्र्यः सुहृत्तमः चिन्तामणिर्गुरुश्रेष्ठो माता हिततमः पिता सिंहो मृगेन्द्रो नागेन्द्रो वासुकिर्नृवरो नृपः वर्णेशो ब्राह्मणश्चेतः कर्णाग्र्यं नमो नमः इत्येतद्वासुदेवस्य विष्णोर्नामसहस्रकम् सर्वापराधशमनं परं भक्तिविवर्धनम् अक्षयं ब्रह्मलोकादि सर्वस्वर्गैकसाधनं विष्णुलोकैकसोपानं सर्वदुःखविनाशनं समस्तसुखदं सद्यः परं निर्वाणदायकम् कामक्रोधादिनिःशेष मनोमलविशोधनं शान्तिदं पावनं नृणां महापातकिनामपि सर्वेषां प्राणिनामाशु सर्वाभीष्टफलप्रदं समस्तविघ्नशमनं सर्वारिष्टविनाशनं घोरदुःखप्रशमनं तीव्रदारिद्र्यनाशनं ऋणत्रयापहं गुह्यं धनधान्ययशस्करं सर्वैश्वर्यप्रदं सर्वसिद्धिदं सर्वधर्मदं तीर्थयज्ञतपोदान व्रतकोटिफलप्रदं जगज्जाड्यप्रशमनं सर्वविद्याप्रवर्तकं राज्यदं भ्रष्टराज्यानां रोगिणां सर्वरोगहृत् वन्ध्यानं सुतदं चाशु क्षीणानां जीवितप्रदं भूतग्रहविषध्वंसि
ग्रहपीडाविनाशनं माङ्गल्यं पुण्यमायुष्यं श्रवणात् पठनाज्जपात् सकृदस्याखिला वेदाः साङ्गामन्त्राश्च कोटिशः पुराणशास्त्रस्मृतयः श्रुताः स्युः पठितास्तथा जप्त्वा अस्यैकाक्षरं श्लोकं पादं वा पठति प्रिये नित्यं सिद्ध्यति सर्वेष्टम् अचिरात् किमुताखिलं नानेन सदृशं सद्यः प्रत्ययं सर्वकर्मसु इदं भद्रे त्वया गोप्यं पाठ्यं स्वार्थैकसिद्धये नावैष्णवाय दातव्यं विकल्पापहतात्मने भक्तिश्रद्धाविहीनाय विष्णुसामान्यदर्शिने देयं पुत्राय शिष्याय सुहृदे हितकाम्यया मत्प्रसादादतो नेदं ग्रहीष्यन्त्यल्पमेधसः कलौ सद्यः फलं कल्पग्रामं नेष्यति नारदः लोकानां भाग्यहीनानां येन दुःखं विनश्यति द्वित्रेषु वैष्णवेषु एतदार्यावर्ते भविष्यति नास्ति विष्णोः परं धाम नास्ति विष्णोः परं तपः नास्ति विष्णोः परो धर्मो नास्ति मन्त्रो ह्यवैष्णवः नास्ति विष्णोः परं सत्यं नास्ति विष्णोः परो जपः नास्ति विष्णोः परं ध्यानं नास्ति विष्णोः परा गतिः नास्ति विष्णोः परं धाम नास्ति विष्णोः परं तपः नास्ति विष्णोः परो धर्मो नास्ति मन्त्रो ह्यवैष्णवः नास्ति विष्णोः परं सत्यं नास्ति विष्णोः परो जपः नास्ति विष्णोः परं ध्यानं नास्ति विष्णोः परा गतिः किं तस्य बहुभिर्मन्त्रैः शास्त्रैः किं बहुविस्तरैः वाजपेयसहस्रैर्वा भक्तिर्यस्य जनार्दने सर्वतीर्थमयो विष्णुः सर्वशास्त्रमयः प्रभुः सर्वक्रतुमयो विष्णुः सत्यं सत्यं वदाम्यहम् आब्रह्मसार सर्वस्वं सर्वमेतन्मयोदितम् पार्वत्युवाच धन्यास्मि अनुगृहीतास्मि कृतार्थास्मि जगत्पते यन्मयेदं श्रुतं स्तोत्रं त्वद्रहस्यं सुदुर्लभम् अहो बत महत्कष्टं समस्तसुखदे हरौ विद्यमानेऽपि देवेश मूढाः क्लिश्यन्ति संसृतौ यमुद्दिश्य सदा नाथो महेशोऽपि दिगम्बरः जटिलो भस्मलिप्ताङ्गो तपस्वी वीक्ष्यते जनैः ततोऽधिकोऽस्ति को देवो लक्ष्मीकान्तान्मधुद्विषः यत्तत्त्वं चिन्त्यते नित्यं त्वया योगेश्वरेण हि ततः परं किमधिकं पदं श्रीपुरुषोत्तमात् तमविज्ञाय कं मूढा यजन्ते ज्ञानमानिनः मुषितास्मि त्वया नाथ चिरं यदयमीश्वरः प्रकाशितो न मे यस्मात् त्वदाद्या दिव्यशक्तयः अहो सर्वेश्वरो विष्णुः सर्वदेवोत्तमोत्तमः भवदादिगुरुर्मूढैः सामान्य इव वीक्ष्यते महीयसां हि माहात्म्यं भजमानान् भजन्ति ते द्विषतोऽपि वृथा पापान् नोपेक्षन्ते क्षमान्विताः मयापि बाल्ये स्वपितुः प्रजा दृष्टा बुभुक्षिता दुःखादशक्ता सम्पोष्टुं श्रियमाराध्य वैभृता तया सन्निहिताभ्यश्च
प्रजाभ्यो भवदादयः विलसन्ति सशक्राद्याः ससुहृन्मित्रबान्धवाः तया विना क्व देवत्वं क्वैश्वर्यं क्व परिग्रहः सर्वे भवन्ति जीवन्तो यातनास्विव संस्थिताः तामृतेनैव धर्मोऽर्थः कामो मोक्षोऽपि दूरतः क्षुधितानां दुर्गतानां कुतो योगसमाधयः स च संसारसारैकः सर्वलोकैकनायकः वशगाकमलायस्य त्यक्त्वा त्वामपि शङ्कर अनौद्धत्येन शौर्येण रूपेण आर्जवसम्पदा सर्वातिशायि वीर्येण सम्पूर्णस्य महात्मनः कस्तेन तुल्यतामेति देवदेवेन विष्णुना यस्यांशांशावतारेण विना सर्वं विलीयते जगदेतत्तथाप्याहुः दोषायैतद्विमोहिताः नास्य जन्म न वा मृत्युर्नाप्राप्यं स्वार्थमेव च कामाद्यासक्तचित्तत्वात् किन्तु सर्वेश्वरप्रभो त्वन्मयत्वात् प्रमादाद्वा शक्नोमि पठितुं न चेत् विष्णोः सहस्रनामैतत् प्रत्यहं वृषभध्वज नाम्नैकेन तु येन स्यात् तत्फलं ब्रूहि मे प्रभो महादेव उवाच राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीमहापुराणे पाद्म उत्तरखण्डे पार्वतीमहादेवसंवादे विष्णोर्नामसहस्रकं समाप्तम्।